प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारस्रवन्त्येव यन्मूर्त्या शर्करायितम्। भारतीय दर्शनेषु वैशेषिक दर्शनं प्रमुखं स्थानम् आवहति। अस्मिन् शास्त्रे विशेषरूपेण प्रमेयाणां निरूपणं कृतं वर्तते। वैशेषिक दर्शने द्रव्यादयः पदार्थाः निरूपिताः। तेषु पदार्थेषु समवाय नामकः कश्चन सम्बन्धः अन्यतमः भवति। अस्य सम्बन्धस्य विषये महती चर्चा दार्शनिकानां ग्रन्थेषु वरीवर्ति। वयम् इदानीं समवायस्य विषये वैशेषिकदर्शने किमुक्तम्, अन्यैः आचार्यैः समवायः न स्वीकर्तव्यः इति कुतः उक्तम्, समवायः स्वीकर्तव्यः इत्यत्र कानि समाधानानि भवन्ति इति संक्षेपेण निरूपयामः। वैशेषिकदर्शने सप्तमाध्याये इह इदम् इति यतः कार्यकारणयोः स समवायः इति सूत्रितम्। कार्यं पटादिः, कारणं तन्तुप्रभृतिः। तन्तुप्रभृतिषु कारणेषु पटप्रभृतिकं कार्यं वर्तते। इह तन्तुषु पटः इति प्रत्ययः यतः भवति, यस्मात् सम्बन्धात् भवति, सः कार्यकारणयोः विशिष्टबुद्धि नियामकः सम्बन्धः भवति समवायः इति। अनेन अवयविनोः समवाय सम्बन्धः अस्ति इति ज्ञातम्। ततः एतेन गुणत्वे भावे च सर्वेन्द्रियं ज्ञानं व्याख्यातम् इति अन्यत् सूत्रं यदि पर्यालोच्यते, जातिव्यक्त्योः अपि समवाय सम्बन्धः स्वीकर्तव्यः इति ज्ञायते। आत्मसमवायात् आत्मगुणेषु इति सूत्रं गुणगुणिनोः समवाय सम्बन्धं ब्रूते। तत्समवायात् कर्मगुणेषु इति सूत्रं क्रियायाः स्वाश्रये द्रव्ये समवाय सम्बन्धः भवति इति प्रतिपादयति। इदं सर्वमपि मनसि निधाय तात्पर्यटीकायां अवयवावयविनौ गुणगुणिनौ क्रियाक्रियावन्तौ जाति जातिमन्तौ च मिथः
संबद्धौ अनुभूयेते इति कथितम्। परंतु द्रव्यस्य नित्यस्य तत्र वर्तमानस्य विशेषाख्यस्य पदार्थस्य च समवाय संबंधः इति विषये स्पष्टं नोक्तम्। अयं विशेषाख्यः पदार्थः वैशेषिक दर्शने प्रसिद्धः। इह इदम् इति यतः कार्यकारणयोः समवायः इति सूत्रे सत्यपि व्याख्याता प्रशस्तपादाचार्यः भाष्ये अयुतसिद्धानां आधार आधार्यभूतानां यस्संबंधः इह प्रत्यय हेतुः स समवायः इति अभिहितवान्। स च सर्वं संगृह्य आधार्य आधारभूतानाम् इति प्रत्यपादयत्। अत्र अंशद्वयं मुख्यम्। अयुत सिद्धत्वम् आधार आधेय भाव आपन्नत्वं च। इह तंतुषु पटः इह द्रव्ये गुणकर्मणि इह द्रव्य गुणकर्मसु सत्ता इह नित्यद्रव्ये अन्त्याः विशेषाः इति प्रत्यय दर्शनात् इति प्रशस्तपाद भाष्यम्। आधार आधेय भावः केषाञ्चित् वर्तमानः समवाय संबंधं विना न संभवति इति सः प्रतिपादयामास। अत्र समवायाख्यः संबंधः किमर्थं स्वीकर्तव्यः इति पश्यामः। भाष्ये उक्तं संयोगः पृथक् स्थितयोः द्रव्ययोः भवति, समवायस्तु अपृथक् स्थितयोः पदार्थयोः भवति। अतः अत्र संयोगः न भवितुमर्हति। अतिरिक्तः समवाय संबंधः स्वीकर्तव्यः इति आशयः। द्वितीय हेतुः संयोगः कर्मणा जायते, संयोगः संयोगेन जायते। तंतूनां पटस्य च यः संबंधः सः संबंधः कर्मणा न जायते, तथा संयोगेनापि न जायते। अपि च संयोगः विभागेन नश्यति, तंतुपटादि संबंधस्तु विभागेन न नश्यति। अयं संबंधस्तु सर्वदा तिष्ठति। संयोगः तावत् आधाराधेय भावं विना स्वतंत्रतया वर्तमानयोः घटपटयोः घटद्वयस्य च भवितुम् अर्हति। आधार आधेय भावे सत्येव तंतुपटयोः
समवायः स्वीक्रियते। एवञ्च समवायः संयोगात् विलक्षणः इति चतुर्भिः हेतुभिः प्रशस्तपादभाष्यं प्रतिपादयति। अयञ्च समवायः एक एव स च नित्यः इति स्वीक्रियते। तर्कसंग्रहे च समवायस्तु एक एव इत्युक्तम्। यथा सप्ता जातिः सत् सत् इति अनुगत प्रतीति बलात् एका भवति, तथा समवायोपि अवयवावयवि गुणगुण्यादिषु सर्वत्र एकरूपः उपलभ्यते इति कृत्वा समवायः एक एव इति स्वीक्रियते। वैशेषिकसूत्रं सदिति द्रव्यगुणकर्मसु सा सत्ता इति। एवं समवायस्यापि एकरूपत्वं वर्तते इति कृत्वा एकत्वं स्वीकर्तव्यम्। एवञ्चेत् संयोगोऽपि एकः भवतु सर्वत्र इति प्रश्नः। तत्र एवं समाधानम् उच्यते वैशेषिकैः। संयोगस्य भेदे कारणभेदः प्रयोजकः। कारण अनुरोधेन संयोगः भिद्यते, कारणानि भिद्यन्ते, संयोगाः भिद्यन्ते। समवायस्य तु कारणमेव नास्ति। अतः कारणभेदात् समवायस्य भेदः वक्तुं न शक्यते इति। इतः परं कश्चन प्रश्नः अस्तु, घटे द्रव्ये रूपं समवाय संबंधेन अस्ति, रूपस्य घटस्य च समवाय संबंधः। स च संबंधः केन संबंधेन घटे अस्ति इति कश्चित् प्रश्नः। रूपस्य यः संबंधः समवायः घटे अस्ति, स समवायः यदि समवायांतरेण घटे स्यात् तर्हि सोऽपि समवायः समवायांतरम् अपेक्षते इति अनवस्था भवेत्। अतः समवायः स्वस्य आश्रये स्वरूप संबंधेन वर्तते इति स्वीकर्तव्यम्। कया पुनर्वृत्त्या द्रव्यादिषु समवायो वर्तते तादात्म्यात् इति प्रशस्तपादाचार्यः। केचन आचार्याः समवायस्य स्वाश्रये विशेषणताख्य संबंधं स्वीकुर्वन्ति। एवं समवायः नित्यः एकः संबंधः अवयव अवयविनोः गुणगुणिनोः क्रियाक्रियावतोः जातिव्यक्त्योः नित्यद्रव्य विशेषयोश्च स्वीकर्तव्यः इति स्थिते अन्ये दार्शनिकाः समवायं नाभ्युपगच्छन्ति। तत् पश्यामः।
विशिष्य वेदान्तिनः समवायं नाभ्युपगच्छन्ति। प्राभाकराः मीमांसकाः समवायम् अभ्युपगच्छन्ति, परन्तु तैः अभ्युपगतः समवायः वैशेषिक अभ्युपगतात् समवायात् भिन्नः। ब्रह्मसूत्रेषु भगवता बादरायणेन समवाय अभ्युपगमाच्च साम्यात् अनवस्थितेः इति प्रभृतिभिः सूत्रैः समवायस्य खण्डनं कृतं। श्रीमच्छङ्कराचार्याः एवं तत्र विवृण्वन्ति। समवायः यदि समवायांतरेण तिष्ठेत् तर्हि अनवस्था भवति इति। अयम् आशयः परमाणुद्वयं यथा द्यणुकं जनयतीति ब्रूमः, परमाणुभ्यां द्यणुकस्य च परस्परं भेदः स्वीकर्तव्यः। तार्किकाः तथैव वदन्ति, परमाणुद्वयेन द्यणुकं जायते, परमाणुद्वयं कारणं द्यणुकं कार्यं, कार्यस्य कारणस्य च अत्यन्तं भेदः। भेदे सति इदं द्यणुकं समवायसम्बन्धेन परमाणुषु वर्तते, परमाण्वोः वर्तते इति स्वीकर्तव्यम्। एवञ्च द्यणुकवत् समवायोऽपि स्व समवायीनि यानि परमाणुद्वय द्यणुकरूपाणि तेषु समवायेन सम्बन्धेन वर्तते इति स्वीकर्तव्यम्। समवायोऽपि स्वाश्रयात् अत्यन्तं भिन्न एव। अत्यन्तं भिन्नौ कार्यकारणविशेषौ यथा वा समवायाख्यं सम्बन्धम् अपेक्षेते तद्वत् अत्यन्त भिन्नाः समवायस्य आश्रयाः समवायान्तरम् अपेक्षन्त एव, तर्हि अनवस्था इति तेषाम् आशयः। तत्र वैशेषिकाः वदन्ति, न हि वयम् अत्यन्तभेदः समवायकल्पनस्य बीजत्वेन वदामः। वयं तु जातिव्यक्त्यादीनाम् अपृथक् अवस्थितानां विशिष्टबुद्धिनिर्वाहकत्वेन समवायं स्वीकुर्मः। तथैव प्रशस्तपादाचार्यैः प्रतिपादितम् इति। अपरिग्रहाच्च अत्यन्तम् अनपेक्षा इति सूत्रे अयुतसिद्धत्वं नाम किं, यत् आश्रित्य समवायः कल्प्यते वैशेषिकैः इति प्रश्नः व्यधायि। अपृथक् देशत्वं,
अपृथक् कालत्वम् अपृथक् स्वभावत्वं वा इति विकल्पः कृतः। अपृथक् देशत्वं तावत् वैशेषिकमते वक्तुं न शक्यते। न हि पटस्य तन्तूनाञ्च एकदेशता, तन्तवः अन्यत्र वर्तन्ते स्व अवयवेषु, पटस्तु तन्तुषु वर्तते। अतः अपृथक् देशता वैशेषिकैः वक्तुं न शक्यते। अपृथक् कालता यदि उच्यते तर्हि सव्यदक्षिण गोविषाणयोः अपृथक् कालत्वं वर्तते इति कृत्वा अयुतसिद्धत्वं स्यात्। अपृथक् स्वभावत्वम् अयुतसिद्धत्वं चेत् अवयव अवयविनोः अयुतसिद्धत्वम् अङ्गीकर्त्रा वैशेषिकेण भेदः वक्तुं न शक्यते। अपृथक् स्वभावत्वं नाम तादात्म्यं। तादात्म्ये सति कथं भेदः वक्तुं शक्यते इति। अत्र वैशेषिकाणां समाधानं भाष्ये प्रशस्तपादीये एवं वर्तते। या सा पुनः द्वयोः अन्यतरस्य वा पृथक् गतिमत्वम् इयं तु नित्यानाम् अनित्यानां तु युतेषु आश्रयेषु समवायः युतसिद्धिः इति। अयम् आशयः नित्ययोः संबद्धयोर्द्वयोः पदार्थयोः पृथक् गतिमत्वं युतसिद्धिः अथवा अन्यतरस्य वा गतिमत्वं युतसिद्धिः। द्वयोः परमाण्वोः संयोगिनोः पृथक् गतिमत्वम् अस्ति। अनित्ययोः पृथक् आश्रय आश्रयित्वं युतसिद्धिः। घटपटयोः एतादृश युतसिद्धिः दृष्टा। पटस्य तद्गतरूपस्य च पृथक् गतिमत्वमपि नास्ति, पृथक् आश्रय आश्रयित्वमपि नास्ति। एवञ्च एतादृशमेव अयुतसिद्धत्वम् अङ्गीक्रियते वैशेषिकैः। पटस्य आश्रयाः तन्तवः, शौक्ल्यस्य आश्रयः पटः। आश्रयभेदः वर्तते किल इति चेत् तत्र उच्यते शौक्ल्यस्य आश्रयभूतः पटः संबंधी न तदन्यः इति। तथा च संबंधी भिन्न आश्रय आश्रितत्वं नास्ति। संबंधी भिन्ने आश्रये आश्रितत्वं नास्ति इति कृत्वा संबंधी भिन्न आश्रयाश्रितत्वमेव युतसिद्धिः। सा च समवायिषु न वर्तते इति कंदलीकाराः। यत्र तु द्वयोरपि संबंधिनोः परस्पर परिहारेण व्यतिरिक्त आश्रयित्वं तत्र युतसिद्धिः। न हि पटः शौक्ल्यं विहाय स्व अवयवेषु तिष्ठति इति आशयः।
आचार्याः भामतीकाराः अपि एवमेव अनुवदन्ति। यदि तु संयोगिनोः कार्ययोः सम्बन्धिभ्याम् अन्यदेशत्वं युतसिद्धिः ततः अन्या अयुतसिद्धिः इति भामति। इतः परं अन्यत् दूषणं पश्यामः। अयुतसिद्धत्वं नाम अपृथक् स्थितिमत्वम् इति स्वीकृत्य कश्चन आक्षेपः कृतः वर्तते। नित्ययोः आत्म आकाशयोः अजसंयोगे उभयस्याः अपि युतसिद्धेः अभावात् इति। आत्म आकाशयोः यः नित्यः संयोगः तत्र पृथक् गतिमत्वं युतसिद्धिश्चेत् तदपि नास्ति। संबंधि भिन्न देशवत्वं कार्ययोः संबंधिनोः युतसिद्धिश्चेत् तादृश युतसिद्धिरपि नास्ति। स च संयोगः नित्ययोः आकाशात्मनोः संयोगः नित्यः। तत्र पृथक् गतिमत्वमपि नास्ति, पृथक् आश्रयाश्रितत्वमपि नास्ति। तर्हि तत्रापि समवायः भवतु इति प्रश्नः। तत्र समाधानं किमिति चेत् विभुपदार्थयोः संयोगः वैशेषिकमते न स्वीकृतः इति इदमेकं समाधानम्। यदि नित्यः संयोगः अनुमानेन साध्यते इति ब्रुवन्ति तदानीं तद् अनुमानं वैशेषिकैः खण्डितं वर्तते। एवमेव वेदांत सूत्राणां व्याख्याने श्रीभाष्ये भगवद् रामानुजीये समवायस्य खण्डनं कृतं वर्तते। तेपि आचार्याः शांकरभाष्योक्तरीत्या अनवस्था दूषणं ब्रह्मसूत्रकाराणाम् इष्टम् इति प्रतिपादयन्ति। यदि अपृथक् स्थिति उपलब्धि व्यवहाराणां पदार्थानां जाति व्यक्त्यादीनां अपृथक् स्थितिः अपृथक् उपलब्धिः अपृथक् व्यवहारश्च समवायेनैव निर्वाह्यः इति उच्यते, तदा तस्य समवायस्यापि अपृथक् स्थित्यादिकं वर्तते इति कृत्वा तन्निर्वाहकं हेत्वन्तरम् अन्वेषणीयम्
तर्हि अनवस्थानं भवति इति तैः उक्तम्। समवायस्य स्वाश्रयेण अपृथक् स्थितिमत्वं स्वभावः इति यदि उच्यते तर्हि जातिगुणादीनामेव सः स्वभावः अस्ति इत्युच्यताम्। किमर्थम् अदृष्टचरः समवायः कल्प्यते इति तेषाम् आशयः। धर्मिकल्पनातः वरं धर्मकल्पना इति न्यायः। तेन न्यायेन समवायः नाङ्गीकर्तव्यः इति तेषाम् अभिप्रायः। परन्तु अत्र समाधानं पूर्वमेव वैशेषिकैः उक्तं वर्तते। समवायस्तावत् अतिरिक्तः आवश्यकः। कुतः? समवायः इति कश्चन सम्बन्धः कल्प्यते, तस्य सम्बन्धत्वम् अपि कल्पनीयं। तदपेक्षया जातिगुणादयः ये सिद्धाः सन्ति तेष्वेव स्वरूपेषु सम्बन्धत्वं कल्प्यताम्। सिद्धेषु स्वरूपेषु सम्बन्धत्वकल्पनापेक्षया नूतनः समवायाख्यः सम्बन्धी किमर्थं कल्पनीयः इति प्रश्नः अत्र वर्तते। तत्र समाधानं वैशेषिकैः उच्यते। धर्मिकल्पनातः वरं धर्मकल्पना इति नास्ति। अयं नियमस्तु वर्ततां, नात्र प्रवर्तते। कुतः? पटः तद्गतशौक्ल्यं, तयोः सम्बन्धः स्वरूपसम्बन्धः इति स्वीक्रियते चेत् पटस्वरूपं शौक्ल्यस्वरूपम् इति वक्तव्यम्। एवञ्च अयं स्वरूपसम्बन्धः पटस्वरूपसम्बन्धो वा तद्गतगुणस्वरूपसम्बन्धो वा इति विनिगमनाविरहः भवति। क्लृप्तैः विनिगमनाविरहे कल्प्यम् अन्यत् सिद्ध्यति इति न्यायेन अतिरिक्तः समवाय एव स्वीकर्तव्यः। अपि च अनन्तेषु स्वरूपेषु सम्बन्धत्वकल्पनापेक्षया अतिरिक्तस्य एकस्य समवायस्य सम्बन्धत्वकल्पनं तु लघुभूतं भवति। एवञ्च श्रीभाष्योक्तस्य दूषणस्य समाधानं वैशेषिकोक्तम् एतादृशमेव भवितुम् अर्हति। वेदान्तदेशिकाः विशिष्ट व्यवहार अनुपपत्या समवायः यदि स्वीक्रियते तर्हि ज्ञातो घटः इति विशिष्टव्यवहारः भवति। विशिष्टव्यवहारो नाम गुणादिविशिष्टतया द्रव्यस्य व्यवहारः, तथैव जातिविशिष्टतया द्रव्यगुणकर्मणां व्यवहारः। एतद्व्यवहार निरूपणार्थं कश्चन सम्बन्धः अपेक्षितः। सम्बन्धस्य लक्षणमेव अविशिष्टधीव्यावृत्त विशिष्टबुद्धिनियामकत्वम् इत्येव। एवञ्च ज्ञातो घटः इति
बुद्धिः भवति व्यवहारश्च भवति। ज्ञान विशिष्टतया घटः बुध्यते व्यवह्रियते च तत्रापि कश्चन संबंधः स्वीक्रियताम्। विषय विषयी भावः संबंधः तत्र वर्तते इति चेत् नैयायिकाः विषय विषयी भावम् अतिरिक्तं संबंधं न स्वीकुर्वन्ति। ज्ञातो घटः इत्यत्र घटस्य ज्ञानस्य च यः विषय विषयी भावः संबंधः इत्युच्यते स च संबंधः स्वरूप संबंधः इति तेषां मतम्। एवमेव घटाभावद्भूतलम् इति विशिष्टव्यवहारः भवति इति कृत्वा तत्रापि वैशिष्ट्यरूपः कश्चन संबंधः भवतु इति पृच्छन्ति। तत्र इदं समाधानं वैशेषिकाणाम् आधार आधेययोः विशिष्टबुद्धि विशिष्टव्यवहार नियामकतया कश्चन संबंध समवाय स्वीक्रियते वैशेषिकैः। ज्ञानघटयोः आधाराधेय भावः नास्ति, अयुतसिद्धत्वमपि नास्ति। अतः विषय विषयी भावः अतिरिक्तः कश्चन संबंधः तत्रापि स्वीक्रियताम् इति प्रश्नः न भवति। अभावस्थले वैशिष्ट्यम् इति संबंधः स्वीकर्तुं शक्यते इति प्रश्नस्य समाधानं सिद्धान्तमुक्तावल्यामेव विस्तरेण उक्तं वर्तते। भूतले घटः नास्ति, घट आनेनानन्तरमपि घटाभावबुद्धिः स्यात् इति समाधानं तत्र भवति। घटाभावश्च नित्यः, वैशिष्ट्यमपि नित्यं, तर्हि घट आनेनानन्तरमपि भूतलं घटाभाववत् इति बुद्धिः स्यात्। अतः अभावस्थले समवायवत् वैशिष्ट्यमिति संबंधान्तरं न स्वीकर्तव्यम्। पार्थसारथिमिश्राः शास्त्रदीपिकायां समवाय संबंधम् अदूषयन्। आचार्याः तर्कपादे का पुनः युतसिद्धिः पृथग्गतिमत्वं पृथगाश्रयाश्रयित्वं वा तदभावः अयुतसिद्धिः यद्येवम् अवयवावयविनोः संबंध समवायो न स्यात् विनापि अवयवि चलनेन अवयवानां चलनात् अवयविनः अवयवानांच स्वावयवाश्रितत्वात् अस्ति पृथगाश्रयाश्रितत्वमिति समवाय अनुपपत्तिः इति तेषां ग्रन्थः। पृथग्गतिमत्वं पृथगाश्रयाश्रयित्वम् इति पक्षद्वयम् अत्र अनूदितम्। इदं तु प्रशस्तपादभाष्ये वर्तमानम् एव, अनूद्य सम्यक् खण्डितम्। अवयवि चलनं विनापि अवयवाः चलन्ति, अपि च अवयविनः अवयवानांच पृथक् आश्रय आश्रयित्वरूप युतसिद्धिरेव वर्तते इति। अत्र समाधानं श्रीधराचार्यैः न्यायकन्दल्याम् उक्तं पूर्वमेव उक्तमस्ति। नित्यानां पृथग्गतिमत्वं युतसिद्धिः, अनित्यानां पृथक् आश्रय आश्रयित्वम् अयुतसिद्धिः इति न, संबंधि भिन्न आश्रयाश्रयित्वं युतसिद्धिः इत्येव पूर्वम् अस्माभिः उक्तम्। अतः शास्त्रदीपिकोक्तदूषणम् अपि अत्र परिहृतं मन्तव्यम्।
तत्त्वचिन्तामणिकाराः गङ्गेशोपाध्यायाः चत्वारि अनुमानानि प्रदर्शयन्ति। गुणक्रिया जाति विशिष्ट बुद्धयः विशेषण संबंध विषयाः विशिष्ट बुद्धित्वात् दण्डीति बुद्धिवत् इति प्रथमम् अनुमानम्। पश्यन्तु, दण्डी पुरुषः इति विशिष्ट बुद्धिः भवति। इयं बुद्धिः विशेषणस्य दण्डस्य पुरुषस्य च संयोगाख्यं संबन्धम् अवगाहते। तद्वत् शुक्लः पटः इति बुद्धिरपि कंचन संबंध विशेषम् अवगाहते इति तेषाम् आशयः। स च संबंधः स्वरूप संबंधः भवितुं नार्हति। कथम् इति चेत् नैयायिक अनुमान मर्यादा काचन वर्तते। गुणक्रियादि विशिष्ट बुद्धीनां विषयः समवायः इति कश्चन संबंधः सिद्ध्यति किल। सिद्ध्यन् संबंधः नित्यः एकश्च सिद्ध्यति। यथा ईश्वरानुमाने सिद्ध्यतः ज्ञानस्य प्रयत्नस्य तथा इच्छायाश्च एकत्वे लाघवं नित्यत्वे लाघवम् इति लाघवज्ञानवशात् ईश्वरज्ञानेच्छाकृतीनाम् एकत्वं नित्यत्वं च सिद्ध्यति इति ब्रूमः। तद्वत् अत्रापि एकत्वं नित्यत्वं च सिद्ध्यतः समवायस्य सिद्ध्यति इति आशयः। अनन्तस्वरूपाणां सम्बन्धत्वकल्पनापेक्षया नित्यस्य एकस्य समवायस्य सम्बन्धत्वं वक्तव्यम्। अत्र कश्चित् प्रश्नः, गुणादयः सिद्धाः तेषामेव सम्बन्धत्वं भवतु तर्हि सिद्धसाधनं भवति इति आक्षेपः। गुणादयः पूर्वं सिद्धाः परन्तु तेषां सम्बन्धत्वं तु पूर्वं न सिद्धम्। अत्र धर्मिकल्पनातः वरं धर्मकल्पना इति न्यायेन गुणादीनां पूर्वसिद्धानां सम्बन्धत्वमात्रं कल्पनीयम् इति तर्कताण्डवकाराः श्रीमद्व्यासतीर्थाः वदन्ति। तत्र इदं समाधानं वैशेषिकाणां सम्बन्धस्य सप्रतियोगिकत्वं सानुयोगिकत्वं च अनुभवसिद्धम्। यदि स्वरूपमेव सम्बन्धः तर्हि अनेकेषु भूतलादिस्वरूपेषु सम्बन्धत्वं कल्पनीयम्। रूपप्रतियोगिकत्वादिकं कल्पनीयम्। तदपेक्षया एकस्मिन् समवाये सम्बन्धत्वकल्पना युक्ता भवति इति। तर्हि ईश्वरानुमानेऽपि क्लुप्तेषु जीवेषु एव सर्वज्ञत्वादिकं कल्प्यताम्, ईश्वरोऽपि न सिद्ध्येत् इति प्रश्नः। तत्रोच्यते गुणादयः पूर्वं सिद्धाः तत्र सम्बन्धत्वं कल्प्यते चेत् गौरवमित्युक्तम्। ईश्वरानुमान विषये धर्मी कल्पना वेलायामेव अनेक धर्म विशिष्ट धर्मी कल्प्यते इति कृत्वा
पृथक धर्मकल्पना दोषः नास्ति। अतः संबंधत्व विशिष्ट समवायः एव अनेन अनुमानेन सिद्ध्यति इति कृत्वा ईश्वरानुमानतुल्यत्वमेव वर्तते इति न दोषः। मणिग्रन्थे द्वितीयम् अनुमानम् उक्तं गुणक्रियादि विशिष्ट बुद्धिः विशेषण संबंध निमित्तिका सत्य विशिष्ट बुद्धित्वात् इति। अत्र संबंधस्य निमित्तत्वं किं रूपं, विषयत्वरूपं वा अथवा जनकत्वरूपं वा इति। तत्र संबंधस्य पुनः उच्यते संबंधस्य निमित्तत्वं नाम किं, किं विषयत्वेन निमित्तत्वं वा समवायत्वेन निमित्तत्वं वा। तत्र स्वरूप संबंधत्वं ये वदन्ति तेषाम् अयं प्रश्नः गुणादिस्वरूपाणामेव स्वरूप संबंधत्वेन अनुगतीकृतानां विशिष्ट बुद्धि रूप कार्य हेतुत्वमस्तु, समवायः मास्तु इति विषयत्वेन रूपेण निमित्तत्वपक्षे दोषः। समवायत्वेन रूपेण संबंधस्य निमित्तत्वपक्षे दोषस्तु संबंधत्वेनैव हेतुत्वमस्तु। किमर्थं नित्य संबंधत्व रूपेण समवायत्वेन निमित्तत्वम् उच्यते इति। अत्र समाधानम् उच्यते स्वरूप संबंधत्वं तत्तद् व्यक्ति विश्रांतं, स्वरूपमेव संबंधः, तच्च संबंधत्वं तत्तद् व्यक्तावेव वर्तते। एवञ्च अनुगतत्वं नास्ति इति स्वरूप संबंध स्वीकारे अनुगतत्व उक्तिः न संगच्छते। संबंधत्वेनैव हेतुत्वम् अस्तु इति प्रश्नोऽपि न युक्तः। संबंधत्वेन रूपेण निमित्तत्वं तु वक्तुमेव न शक्यते। न हि संबंधस्य कुत्रापि संबंधत्वेन प्रयोजकत्वं संबंधेन घटो नास्ति इति नोच्यते, संबंधेन घटः भूतले वर्तते इति नोच्यते। अतः विशेष रूपेणैव संबंधः सर्वत्र स्वीकार्यः। एवञ्च प्रकृतेपि नित्य संबंधत्व रूप संबंध विशेष रूपेणैव समवायस्य विशिष्ट बुद्धि नियामकत्वं स्वीकर्तव्यम्। एवं तृतीयानुमानं मणिकारेण उक्तं गुणक्रियादि विशिष्ट बुद्धि संबंधि भिन्न विशेषण संबंध विषया निर्विषयक भाव विशेषणक विशिष्ट बुद्धित्वात् इति। तस्मिन् अनुमाने संबंधि भिन्न इति साध्य कोटौ उक्तम्।
स्वरूपसम्बन्धस्य वारणार्थं अत्र कश्चित् प्रश्नः भवति। काले घटरूपम् इति प्रत्ययः वर्तते, तत्र प्रतीतौ काले घटरूपं कालिकविशेषणता संबंधेन वर्तते इति भासते। तत्र काले घटरूपस्य विशेषणत्वं वक्तुं न शक्यते। कालो हि विशेषणम् अस्यां प्रतीतौ। तथा च संबंधि भिन्न संबंध विषयकत्वं नास्ति इति कृत्वा तत्र व्यभिचारः उक्तः। तस्यापि समाधानं तत्र ग्रंथकारेण वैशेषिक दर्शनानुसारेण उक्तमेव वर्तते। चतुर्थ अनुमानं वर्तते इंद्रिय प्रत्यासत्तित्वेन रूपेण समवाय सिद्ध्यति इति। तत्वचिन्तामणिकाराणाम् इदम् अनुमानम् अपि अत्र स्वीकर्तुं शक्यते। एतदनन्तरम् इंद्रिय प्रत्यासक्तिः नाम इंद्रिय सन्निकर्षः। श्रोत्रेण शब्द साक्षात्कारे समवायं विना अन्य सन्निकर्षः नास्ति। अतः समवायाख्यः सन्निकर्षः स्वीकर्तव्यश्चेत् समवायः स्वीकर्तव्यः इति चिन्तामणिकाराणाम् आशयः। अभावस्थले तु वैशिष्ट्याख्यः अतिरिक्तः सम्बन्धः स्वीकर्तुं न शक्यते इति अस्माभिः पूर्वमेव उक्तमस्ति। तद्विषयेपि विचारः तत्र कृतः। चिन्तामणौ तत्त्वचिन्तामणौ विशेषरूपेण कृतः वर्तते। अत्र समवायस्य सम्बन्धत्वात् सम्बन्धस्य च नित्यत्वे सम्बन्धिनोः नित्यत्वं वक्तव्यमिति कृत्वा जगतः नित्यत्वापत्तिः इति श्रीभाष्ये उक्तमस्ति। शाङ्करभाष्येपि सम्बन्धिद्वयाधीन सद्भावो हि सम्बन्धः न असति एकस्मिन्नपि सम्बन्धिनी भवितुम् अर्हति इति शाङ्करभाष्ये अपि दोषः प्रतिपादितः। तर्कताण्डवकाराः श्रीमद्व्यासतीर्थाः अपि न हि सम्बन्धनाशेपि सम्बन्धिनः स्थितिवत् सम्बन्धिनाशेपि सम्बन्धस्थितिः कुत्रचित् दृष्टा इति समवायस्य विषये आक्षेपं कृतवन्तः। एतेषां सर्वेषाम् आक्षेपाणां एकं समाधानं भवितुमर्हति। पुत्रस्य पित्रा साकं सम्बन्धः पिता पुत्र भाव सम्बन्धः स च सम्बन्धः पितरि नष्टेपि यथा अनुवर्तते तद्वत् अत्र अनुवर्तते इति समाधानं भवति। अत्रैव प्रसंगे गुणगुण्योः भेदाभेदवादः तत्त्वचिन्तामणिकारेण विस्तरेण खण्डितः। एवञ्च भेदाभेदोपि गुणगुणिनोः नास्ति, शुद्धः अभेदोपि नास्ति इति निरूपितं वर्तते। घटस्य शौक्ल्यम् इति प्रतीतिवत् घटः शौक्ल्यम् इति प्रतीति स्यात्
यदि गुणगुणिनोः अभेदः स्वीक्रियते इति मणिकारेण उक्तं वर्तते। एवमेव समवायस्य विषये अन्यैः जैनशास्त्रकारैः बहु विमृष्टं वर्तते। नागेशभट्टाः समवायम् अङ्गीकरोति। समवायः अपृथक् भावः द्रव्यादीनां गुणैर्मतः स नित्यः यत्र हि द्रव्यं न तत्र अनियतो गुणः इति चरकवाक्यं स्वीकृत्य तेन समवायः साधितः। तथा च समवायस्य विषये ग्रान्थिकानां तत्र तत्र मतभेदः वर्तते। वैशेषिकमतरीत्या अस्माभिः अत्र निरूपणं कृतमस्ति। वेदान्तिनस्तु समवायं नाभ्युपगच्छन्ति, लाघवं तत्र भवति अनभ्युपगमे। भगवान् सूत्रकारः समवायं न स्वीकरोति, भाट्टाः न स्वीकुर्वन्ति। तथापि वैशेषिकमतरीत्या मया अत्र प्रतिपादितम्। अत्र तत्त्वचिन्तामणिग्रन्थस्य आचार्याणाम् अस्मद्गुरूणां रामानुजताताचार्याणां ग्रन्थस्य च साहाय्यं स्वीकृतमिति अनेन मया अद्य विरम्यते। धन्यवादः।